श्रद्धयाग्निस्समिध्यते श्रद्धया विन्दते हविः श्रद्धया विन्दते हविः श्रद्धां भगस्य मूर्धनि वचसा वेदयामसि प्रियग्गश्रद्धेदिदासतः प्रियं भोजेषु यज्वसु इदं म उदितं कृधि यथा देवा असुरेषु श्रद्धामुग्रेषु चक्रिरे एवं भोजेषु यज्वसु अस्माकमुदितं कृधि श्रद्धान्देवायजमानाः वायुगोपा उपासते श्रद्धया हूयते हविः श्रद्धां प्रातर्हवामहे श्रद्धां मध्यन्दिनं परि श्रद्धागं सूर्यस्य निमृचि श्रद्धे श्रद्धापयेहमा श्रद्धा देवानधिवस्ते श्रद्धा विश्वमिदं जगत् श्रद्धां कामस्य मातरं हविषा वर्धयामसि